जलदश्यामाः सारंगज्जाघात त्रैलोक्यमण्डपस्तंभाः चत्वारो हरिबाहवः। वाचक शब्दस्य स्वरूपं प्रारब्धम्। तत्र वाचक स्वरूपस्य प्रतिपादकं वाक्यं वर्तते, सूत्रं वर्तते, साक्षात् संकेतितं योऽर्थम् अभिधत्ते स वाचकः। अत्र प्रतिपादितं यत् साक्षात् इति पदस्य अन्वयः संकेतितम् इत्यनेनापि कर्तव्यम्, एवं च अभिधत्ते इति क्रियापदेनापि साक्षात् पदस्य अन्वयः कर्तव्यः। तत्र साक्षात् पदस्य संकेतित पदार्थेन यः अन्वयः कृतः, तेन किं जातम्? वाचक शब्दस्य लाक्षणिके शब्दे अतिव्याप्ति ही वारिता। वट शब्दः यदा साक्षात् संकेतितम् अर्थं वृक्ष विशेषं बोधयति तदा स वाचकः भवति। एवं वटवृक्ष संयोगेन यदि वट शब्दः ग्राम विशेषे संकेतितः जायते, तदा वट शब्दः परंपरया संकेतितं ग्राम विशेष रूपम अर्थम बोधयति। तदा स वट शब्दः लाक्षणिकः उच्यते। एवं राजा इति यह शब्दः राजन् इति यत् पदं वर्तते, तस्य साक्षात् संकेतितः अर्थः प्रशासन कुशलः क्षत्रियः वर्तते। किंतु कालांतरे स राज शब्दः क्षत्रियेतरस्मिन्नपि प्रशासके रूढ़ः। अतः प्रशासक मात्र परत्वेन यदा राज शब्दः प्रयुज्यते तदा स तत्र लाक्षणिकः मन्यते। राजन् इति शब्दः साक्षात् संकेतितम् अर्थं क्षत्रियं प्रशासकं यदा बोधयति तदैव स वाचकः स्वीक्रियते। एवं साक्षादिति संकेतित पदार्थस्य विशेषणत्वेन यदा योज्यते तदा वाचक लक्षणस्य अतिव्याप्तिः लाक्षणिक शब्दे या आसीत् सा निवारिता भवति। पुनः साक्षात् यभिधत्ते इति कथनेन व्यंजकः जः नानार्थकः शब्दः भवति, तत्र अतिव्याप्तिः निवारिता। यथा ह्यः प्रतिपादितं
भोजन प्रसंगे प्रयुक्तस्य सैन्धव शब्दस्य अभिधा लवण विशेषे नियंत्रिता भवति। अतः तदानीं सैन्धव शब्दः अभिधया अश्वविशेष रूपम अर्थम उपस्थापयितुं समर्थः न भवति। अश्वविशेषस्य बोधः व्यंजनया भवति। तदानीं सैन्धव शब्दः व्यंजकः उच्यते। अप्रस्तुतस्य अश्वविशेष रूपस्य अर्थस्य बोधकः सैन्धव शब्दः व्यंजकः तदानीम् उच्यते। सैन्धव शब्दस्य साक्षादेव संकेतः लवण विशेषेपि वर्तते, अश्व विशेषेपि सिंधु देशोद्भवे अश्व विशेषेपि वर्तते। यदि अभिधानक क्रियायाः विशेषणं साक्षात् न दीयते तदा अत्र सैन्धव रूपे व्यंजके शब्दे वाचक लक्षणस्य अतिव्याप्ति भवति। व्यंजकः यः भवति सोपि साक्षादेव संकेतितम् अर्थं बोधयति, किंतु साक्षात् न बोधयति। पूर्वं प्राकरणिकम् अर्थं बोधयित्वा एव अप्राकरणिकम् अर्थं बोधयति। सैन्धव शब्दे अश्वविशेषस्य बोधकत्वं साक्षात् तत्र न भवति, यत्र प्रकरणादिः अभिधाया नियामकः। अतः अभिधानक क्रियायाः विशेषणं साक्षादिति दत्तम्। किंतु साक्षादिति विशेषणम् अभिधानक क्रियायाः न देयम् इति कतिपय टीकाकाराणां मतम् अस्ति। ते कथयन्ति यत् यत्र प्रकरणादिः भवति नियामकः तत्र अभिधा यथा नियमिता भवति तथा तत्र संकेतः अपि नियमितः भवति। अतः संकेतस्य नियमितत्वेन तत्र सैन्धव शब्दस्य लवण विशेष रूपः अर्थः संकेतित एव न भवति। अतः व्यंजकः शब्दः वस्तुतः संकेतितम् अर्थं न बोधयति। प्रकरणादिना अभिधावत् संकेतोपि तत्र लवण विशेषे एव नियमितः भवति। अश्व विशेषे यः संकेतः स तु कुण्ठितः भवति। अतः भोजन प्रसंगे सैन्धव पदस्य अश्व विशेषे संकेतस्य कुण्ठितत्वेन अश्वविशेषः संकेतितः एव अर्थः नास्ति।
अतः व्यंजकः शब्दः संकेतितम् अर्थं न बोधयति। तत्र वाचकत्वलक्षणस्य अतिप्रसंग एव न वर्तते। अतः साक्षादिति विशेषणम् अभिधानक्रियायाः न मन्तव्यम्। तत्र विवरण टीकायाः पंक्तिः वर्तते, अभिधायाः कुण्ठितत्वे तद्ग्राहक संकेतस्यापि कुण्ठितत्वोपगमात् इति। किन्तु ये संकेतस्य कुण्ठितत्वं न स्वीकुर्वन्ति तेषां मते साक्षादिति विशेषणम् अभिधानक्रियायाः अपि देयम्। एतत् पूर्वं सर्वं विचारितम्। वाचकलक्षणस्य यत् सूत्रं वर्तते तस्य विवरणम् एवं कृतम् अस्ति। यः अगृहीतसंकेतस्य शब्दस्य अर्थप्रतीतेः अभावात् संकेतसहाय एव शब्दः अर्थविशेषं प्रतिपादयति इति यस्य यत्र अव्यवधानेन संकेतो गृह्यते स तस्य वाचकः इति। अत्र यह शब्दस्य अर्थः वर्तते लोकः, लोकव्यवहारे स एव शब्दः अर्थं प्रत्याययति, बोधयति, यस्य शब्दस्य संकेतः तस्मिन्नर्थे ज्ञातः भवति। यदि गो शब्दस्य गविसक् संकेतः केनचित् न गृहीतः तदा गो शब्दस्य श्रवणेपि श्रोतुः आत्मनि गो पदार्थस्य उपस्थितिः न भवति। एवं संकेतः यः वर्तते स संकेतः शब्दस्य अर्थोपस्थापने सहायकः भवति। अत्र संकेतः इति पदं प्रयुक्तं। संकेत पदस्य कः अर्थः? तत्र माणिक्यचन्द्रस्य संकेत टीका वदति, संकेतो नाम शब्दार्थयोः संबंध निर्धारणम्। गो शब्दस्य गोरूपार्थेन यः संबंधः वर्तते तस्य निर्धारणं निश्चयः संकेतः अस्ति। एवं अत्र प्रयुक्तं संकेत इति पदं संबंध ज्ञानस्य बोधकं, संबंधावधारणस्य बोधकम्। यदि कस्यचन शब्दस्य केनचित् अर्थेन यः संबंधः वर्तते स संबंधः यदि न ज्ञातः
तदा अर्थोपस्थिति न भवति। अतः संबंधावधारणम शब्दा शब्दाजायमानायाः अर्थप्रतीतेः सहायकं भवति। अन्यत्र संकेत शब्दस्य अर्थः इच्छाकृता वर्तते। तत्रापि इच्छा अस्ति। केषाञ्चित् मते, प्राचां नैयायिकानां मते, ईश्वरस्य इच्छा। ईश्वरेणैव शब्दानाम् अर्थस्य सम्बन्धः निश्चितः। गो शब्दः गोरूपम् अर्थं बोधयतु इति ईश्वरेच्छा या वर्तते, कुत्र शब्दार्थयोः सा इच्छा एव संकेतः उच्यते। गो पदार्थः गोरूपम् अर्थं बोधयतु इत्यत्र गो शब्दः गोरूपम् अर्थं बोधयतु इत्यत्र गो शब्दः विशेष्यभूतः वर्तते, अर्थश्च विशेषणभूतः। यतो हि नैयायिकमते प्रथमान्तस्यैव अर्थः मुख्य विशेष्यत्वेन शाब्दबोधे भाषते। यदि एवं क्रियते, गो शब्देन गोरूपार्थः बोद्धव्यः, तदा अत्र गोपदार्थः एव विशेष्यः भवति। गो शब्दः विशेषणम्। अतः ईश्वरेच्छा तो ईश्वरे तिष्ठति समवायेन, किंतु शब्दे अर्थे च विशेष्यता संबंधेन प्रकारता संबंधेन वा, अर्थात विशेष्यता प्रकारता रूप विषयता संबंधेन तत्र तिष्ठति। अतः ईश्वरेच्छा एव शब्दम अर्थेन युनक्ति। सा ईश्वरेच्छा संकेतः अस्ति। यदि ईश्वरेच्छा रूपः यत्र संकेतः गृह्यते, तदा तु संकेतस्य साक्षातिति विशेषणस्य दानं व्यर्थं भवति। लाक्षणिके शब्दे हि ईश्वरस्य संकेत एव नास्ति। वट शब्दस्य ईश्वरेच्छा रूपः संकेतः वृक्ष विशेषे एव अस्ति, न तु ग्रामे। अतः ईश्वरेच्छा संकेतः इति अत्र काव्य प्रकाशे स्वीकर्तुं न शक्यते। अतः इच्छा मात्रम् अत्र संकेत इति स्वीकरणीयम्। तर्हि कस्य इच्छा? ईश्वरस्य भवेत्, अन्यस्य वा भवेत्। अतएव
प्रवर्तकेच्छा इव संकेतः इति आशादरभट्टेन कोविदानंद ग्रंथे उक्तम्। ईसा जा प्रवर्तकेच्छा वर्तते तस्याः ज्ञानम् अपेक्षितम्। ईसा इच्छा जा अस्ति सैव वस्तुतः मम्मटमते अभिधा नास्ति। अभिधा व्यापारस्य इच्छारूपः संकेतः सहायकः वर्तते। तत्र एकम् उदाहरणं दत्तम् अस्ति। बाणः यदा धनुषि स्थाप्य संचाल्यते तदा तत्र वेगरूपः व्यापारः भवति। किन्तु धनुर्धरः संधानात् प्राक् बाणं लक्ष्याभिमुखं करोति। लक्ष्य सम्मुखत्वं बाणे भवेत्। लक्ष्य सम्मुखता एवं लक्ष्य सम्मुखता यदा भवति तदनन्तरं बाणः अनुसन्धीयते तर्हि लक्ष्यं बाणः भिनत्ति एवं बाणे तदनन्तरं व्यापारः भवति, वेगरूपः व्यापारः। तथैव अत्र शब्दस्य संकेतस्तु पूर्वतः एव तत्र अस्ति निर्धारितः, किन्तु प्रयोगकाले शब्दे व्यापारः अभिधारूपः अत्र स्वीक्रियते। लक्ष्य सम्मुखतां विना यथा बाणः न भेत्तुम् अलम् तथैव संकेतं विना, संकेतज्ञानं विना शब्दः श्रोतरि अर्थम् उपस्थापयितुं समर्थः न भवति। तदेव अत्र उच्यते न गृहीतः संकेतः न ज्ञातः संकेतः यस्य तस्य शब्दस्य अर्थ प्रतीतेः अभावात्, अर्थात अर्थ प्रत्यायना भावात्, अर्थबोधकत्वा भावात् एवं निश्चीयते कार्य कारण भावः फलति कि संकेत सहायः एव शब्दः अर्थ विशेषं प्रतिपादयति। यदर्थ विषयकः संकेतग्रहः भवति तदर्थ विषया एव तस्मात् शब्दात् उपस्थितिः भवति। गो शब्दस्य गोरूपार्थे संकेतग्रहः जातः। संकेतग्रह विषयः गोपदार्थः, तर्हि गो शब्द श्रवणात् तदैव गोपदार्थस्य उपस्थितिः भवति, न तु गो शब्द श्रवणेन अश्वपदार्थस्य उपस्थितिः भवति। अयं प्रवर्तकेच्छारूपः यः संकेतः भवति स यथा साक्षात् भवति
तथैव परंपरयापि भवति। लोकव्यवहारे व्यवहारः संकेतग्राहकः। लोकव्यवहारे एव लोकव्यवहारे एव राजपदेन प्रशासक क्षत्रियस्य बोधः इति निश्चितम्। लोकव्यवहारे नैव राजपदस्य क्षत्रियविशेषे संकेतः सूचितः। एवं पश्चात् लोकव्यवहारे नैव क्षत्रियेतरस्मिन्नपि राजपदस्य संकेतः सूचितः। अतः संकेतः परंपरयापि भवति, साक्षादपि भवति। तत्र साक्षात् संकेतितस्य अर्थस्य बोधः येन शब्देन भवति स एव वाचकः न तु लाक्षणिकः इति अर्थः निष्पन्नः भवति। संकेत सायः एव शब्दः अर्थविशेषं प्रतिपादयति। अर्थविशेषस्य उपस्थितिं जनयति। इति शब्दः यत्र कारणत्वस्य बोधकः इति कारणात् यस्य शब्दस्य यत्र यस्मिन्नर्थे अव्यवधानेन संकेतः गृह्यते स तस्य वाचकः भवति इति वृत्तिग्रन्थस्य अभिप्रायो वर्तते। ये केचन पारिभाषिकाः शब्दाः सन्ति, यथा व्याकरणे टी शब्दः वर्तते। टी शब्दः वाचकः अस्ति अथवा लाक्षणिकः अस्ति अथवा व्यंजकः अस्ति इति विचारः यदा क्रियते तदा केचन टीकाकाराः वदन्ति टी घू प्रभृतयः पारिभाषिकाः शब्दाः ये सन्ति ते व्यंजकाः एव सन्ति। यतो हि एतेषां शब्दानां तेषु अर्थेषु आजानिकः लोक प्रसिद्धः तत्र संकेतः एव नास्ति, अपितु अचोन्त्यादि टी इति पाणिनिना तस्य अर्थः संकेतितः। टी घु प्रभृतयः शब्दाः लाक्षणिकाः अपि वक्तुं न शक्यन्ते, यतो हि येषां कश्चित् संकेतितः अर्थः वाच्यः एव नास्ति। वाच्यार्थबाधे सत्येव लक्षणायाः अवसरः भवति। टी घु प्रभृतीनाम् अर्थस्तु अस्ति, अतएव प्रातिपदिकत्वात् प्राक्टेः प्राच्यटेः इत्यादि सूत्रे विभक्तेः उत्पत्तिः भवति।
अतएव लिखितं टीघुभादिपदे पाणिनि संकेतत्वेन तु व्यंजना न हि तत्राभिधा संभवति आजानिक प्रयोग दिरहात्। क्वचित् पारिभाषिकेषु शब्देषु अनभिधायकत्वादेव न लक्षणा मुख्यार्थयोगा संभवात्। मुख्यार्थस्य योगः एव नास्ति। एवं काव्यप्रकाशस्य एनं ग्रन्थम् आश्रित्य बहवः विचाराः टीकासु लभ्यन्ते, ये स्वयं अध्येतुं शक्यन्ते। अस्तु, पुनः अग्रिमः ग्रन्थः द्रष्टव्यः। पूर्वम् उक्तं यत् साक्षात् संकेतितस्य अर्थस्य बोधकः शब्दः वाचकः भवति। तर्हि जिज्ञासा भवति, शब्दस्य संकेतितः अर्थः कः? यं संकेतितम् अर्थं वाचकः शब्दः बोधयति। अतः अग्रिमः ग्रन्थः वर्तते संकेतितश्चतुर्भेदः जात्यादिः जातिरेव वा। शब्दस्य साक्षात् संकेतितः अर्थः जात्यादिः अस्ति। स जात्यादिः कीदृशः अस्ति? चतुर्भेदः। चत्वारः भेदाः यस्य सः। ते चत्वारः भेदाः के सन्ति? तर्हि जातिः वर्तते, गुणः वर्तते, क्रिया वर्तते, यदृच्छा। यदृच्छा इत्यनेन यदृच्छया कल्पितः धर्मः, स्वेच्छया कल्पितः संज्ञारूपः धर्मः यदृच्छा सन्निवेशितः इति अग्रे वक्ष्यति। एवं संकेतिताः अर्थाः चत्वारः सन्ति: जाति, गुणः, क्रिया, यदृच्छा सन्निवेशितश्च। एते उपाधयः सन्ति। एते व्यक्तौ तिष्ठन्ति। अतः व्यक्तेः एते धर्माः सन्ति। यथा उच्यते, एकस्यामेव व्यक्तौ व्यवहारः भवति। अयं गौः अस्ति, अयं शुक्लः अस्ति, अयं चलः वर्तते, चलनक्रियावान् वर्तते, अयं डित्थसंज्ञकः अस्ति, डित्थः अस्ति। अत्र एकस्मिन्नेव व्यक्तिविशेषे गोशब्देन गोत्वरूपः धर्मः, यह जातिः उच्यते। शुक्लशब्दः शुक्लगुणं तत्र बोधयति। चलः शब्दः चलनक्रियां बोधयति। डित्थशब्दः डित्थसंज्ञाम्। एवं एकस्मिन्नेव व्यक्तिविशेषे
चत्वारः धर्माः चत्वारः उपाधयः इमे भवन्ति जाति गुणः क्रिया गोत्व जातिः शुक्ल गुणः चलन क्रिया डित्थ संज्ञा चेति। महाभाष्यकारस्य चतुष्टयी शब्दानां प्रवृत्तिः इति मतम् आश्रित्य अयं पक्षः उपस्थापितः। किन्तु अन्येषां मतं वर्तते जातिरेव वा अथवा संकेतितः अर्थः जातिः एव वर्तते। इदं मतं मीमांसकानां वर्तते जातिः एव सर्वत्र अस्ति। तत्र शुक्लगुणेपि शुक्लत्व जाति, अतः शुक्ल शब्दस्य संकेतितः अर्थः अस्ति शुक्लगुणे वर्तमाना शुक्लत्व जाति। एवं चलः शब्दस्य संकेतितः अर्थः वर्तते चलन क्रियायां विद्यमाना चलनत्वनामिका जातिः। एवं डित्थ शब्दस्य संकेतितः अर्थः वर्तते संगिनी व्यक्ति विशेषे अथवा संज्ञा या वर्तते शब्द रूपा या संज्ञा तत्र विद्यमाना शब्दगता डित्थत्व जातिः। डित्थ शब्दस्य संकेतितः अर्थः डित्थत्वनामिका व्यक्ति विशेष रूपार्थगता जातिः अथवा संज्ञा रूप शब्दगता डित्थत्व जातिः। अतः जाति एव सर्वेषां शब्दानां संकेतितः अर्थः अस्ति इति कारिकायाः स्थूलः अर्थः वर्तते। संकेतितश्चतुर्भेदो जात्यादिः जातिरेव वा। इदानीं वृत्तिग्रन्थः प्रतिपाद्यते। वृत्तिग्रन्थः वर्तते यद्यपि अर्थक्रियाकारितया प्रवृत्ति निवृत्ति योग्या व्यक्ति एव तथापि आनन्त्यात् व्यभिचारात् च तत्र संकेतः कर्तुं न युज्यते इति गौ शुक्लश्चलो डित्थ इत्यादीनां विषय विभागो न प्राप्नोति इति च तदुपाधौ एव संकेतः। अत्र मुख्यः वाक्यार्थः वर्तते तदुपाधौ एव संकेतः। तदिति पदेन अत्र व्यक्तिः गृह्यते। अतः व्यक्तेः यः उपाधिः वर्तते यः वर्तते धर्मः। कः धर्मः? अनुपदमेव प्रोक्तं जात्यादि रूपः धर्मः अथवा मतांतरेण केवल जाति रूपः धर्मः। तस्मिन्नेव धर्मे उपाधौ संकेतः स्वीक्रियते। संकेतग्रहः तत्रैव भवति। संकेतग्रहस्य साक्षात् विषयता व्यक्तेः उपाधौ एव स्वीक्रियते। तदुपाधौ एव संकेतः व्यक्तेः उपाधौ एव संकेतः।
अत्र प्रश्नः भवति, गो शब्दः वर्तते, तस्य गो व्यक्तौ एव संकेतः कथं न स्वीक्रियते? गो व्यक्तौ विद्यमाना जा वर्तते जाति गोत्व जाति, तत्र गो शब्दस्य संकेतः कथं स्वीक्रियते? व्यवहारे दृश्यते, व्यवहारः भवति प्रवृत्ति निवृत्ति रूपः। शब्द हेतु का या प्रवृत्ति ही वर्तते, निवृत्ति ही सा व्यवहारः उच्यते। शब्द प्रयोगः प्रवृत्तये निवृत्तये वा भवति। कश्चित् वदति गाम आनय, एतत् वाक्यं श्रुत्वा श्रोता गो व्यक्ति विशेषः यः वर्तते अथवा गो व्यक्ति या वर्तते, तां व्यक्तिमेव आनेतुं प्रवर्तते। आनयनस्य कर्मता व्यक्तौ एव संभवति, न तु व्यक्तौ विद्यमानायां जातौ आनयन क्रिया कर्मता साक्षात् संभवति। एवं यदि उच्यते गाम न आनय अश्वम आनय, तो गाम न आनय इति कः उच्यते? यह गवानयने प्रवृत्तः अस्ति। तो गो व्यक्ति विशेषस्य आनयने यह प्रवृत्तः कश्चन पुरुषः वर्तते, स एव गाम न आनय इति वाक्येन गवानयनात् निवार्यते। एवं प्रवृत्तेः योग्या निवृत्तेः योग्या व्यक्ति एव भवति। गाम दोग्धि दोहनम गो व्यक्तेः एव भवति, न तु गविविद्यमानस्य गोत्वस्य दोहनम भवति। अर्थक्रिया प्रयोजन सिद्धि जा वर्तते, सा व्यक्त्या भवति। अतः अर्थक्रियाकारितया प्रयोजन रूपा जा क्रिया वर्तते, तस्याः कारितया मने साधकतया प्रवृत्ति निवृत्ति योग्या यद्यपि व्यक्ति ही एव भवति। एतदेव प्रतिपाद्यते यत् यद्यपि अर्थक्रियाकारितया प्रवृत्ति निवृत्ति योग्या व्यक्ति ही एव भवति। तर्हि व्यक्तौ एव व्यवहारे अनुभवः वर्तते यत् प्रवृत्तेः विषयः निवृत्तेश्च विषयः व्यक्तिः एव भवति। अतः व्यक्तौ एव संकेतः कथं न स्वीक्रियते? तो यद्यपि अर्थक्रियाकारितया प्रवृत्ति निवृत्ति योग्या व्यक्तिः एव भवति, तथापि
तत्र संकेतः कर्तुं न युज्यते। तत्र व्यक्तौ संकेतः कर्तुं न शक्यते। कस्मात् कारणात्? तर्हि कारणद्वयं दीयते। आनन्त्यात् व्यक्तीनाम् अनन्तत्वात्। कल्पना क्रियताम् यत् कश्चित् बालः न जानाति यद् अयं पशुः केन शब्देन उच्यते। तदा स पृच्छति, अयं कः अस्ति, अर्थात केन शब्देन अयम् उच्यते। तदा केनचित् उच्यते अयं गौः। तो गो शब्दस्य संकेतग्रहः गो व्यक्ति विशेषे तत्र बालस्य जातः इति यदि स्वीक्रियते कि गो शब्दार्थं स तमेव गो व्यक्ति विशेषं निश्चितवान्, तदा तु गो शब्देन स बालः अन्यं गो व्यक्ति विशेषं न बोधेत। किंतु एकस्मिन् व्यक्ति विशेषे संकेतग्रह यदा जायते तदा बालकः गो शब्देन अन्यम् अपि व्यक्ति विशेषं जानाति। अतएव अन्यं व्यक्ति विशेषं दृष्ट्वा स्वयमेव वदति अयं गौः। इत्थं यत्र गो व्यक्ति विशेषे संकेतग्रहस्य अभावः अस्ति तस्यापि गो शब्देन उपस्थितिः अनुभव सिद्धा वर्तते। व्यक्त्यंतरे गो शब्दस्य संकेतग्रहः अभूत्, किंतु तमेव बालकं प्रति यदि उच्यते गामानय तर्हि अन्यः गो व्यक्ति विशेषः यदि भवति तो तमपि आनेतुं प्रवर्तते। अनेन तस्य आत्मनि गो शब्द श्रवणात् व्यक्ति विशेषान्तरस्यापि बोधः जातः यत्र संकेतः नास्ति। तर्हि संकेतग्रहस्य एवं अर्थबोधस्य यह कार्यकारण भावः स्वीकृतः वर्तते, स कार्यकारण भावः विघटितः भवति। अन्वयेन व्यतिरेकेन च पदार्थयोः मध्ये कार्यकारण भावः निश्चीयते। दंड सत्वे घटः भवति, दंडाभावे घटः न भवति। अतः दंडस्य घटं प्रति कारणता निश्चीयते। एवं दंडस्य घटेन सह अन्वयोपि वर्तते। एवं च दंडाभावे सति घटाभावः अपि भवति। एवं अन्वयेन व्यभिचारेण च कार्यकारणभावस्य निर्णयः भवति। यदि तु व्यभिचारः उपस्थितः भवति तदा कार्यकारणभावः यः कल्पितः भवति स विघटितः भवति। तत्र अन्वयः वर्तते, तत्सत्त्वे तत्सत्त्वम् अन्वयः, किंतु तद
तत्सत्त्वेपि तस्य अभावः इति उच्यते, तर्हि उच्यते अन्वय व्यभिचारः। एवं तस्य अभावः इति व्यतिरेक सहचारः वर्तते, अर्थात सहचारः द्विविधः भवति, अन्वय सहचारः व्यतिरेक सहचारः। तो यत्र सहचारः भवति तत्रैव कारण भावः, और व्यभिचारः यदि भवति तदा न। तो एवं व्यभिचारोपि द्विविधः जातः, तस्य सत्त्वे तस्य अभावः इति अन्वय व्यभिचारः, तस्य अभावेपि तस्य सत्त्वम् इति व्यतिरेक व्यभिचारः। अत्र व्यभिचारात् इति प्रयुक्तं वर्तते पदम्, तेन अत्र व्यतिरेक व्यभिचारः ग्राह्यः, कि व्यक्तौ एव संकेतः यदा स्वीक्रियते तर्हि संकेतग्रह अर्थोपस्थित्योः यः कार्यकारण भावः कल्पितः भवति तत्र व्यतिरेक व्यभिचारः भवति, अर्थात अनुभव सिद्धः कार्यकारण भावः विघटितः भवति यदि व्यक्तौ संकेतः स्वीक्रियते। यतो हि यत्र व्यक्तौ संकेतग्रहाभावः तस्यापि व्यक्ति विशेषस्य तेन शब्देन उपस्थितिः भवति। एवं संकेतग्रह रूप कारणाभावेपि तच्छब्दजन्योपस्थिति रूप कार्यसत्वम् तदभावेपि तत्सत्वम् इति व्यतिरेक व्यभिचारः आगच्छति। अतः व्यक्तौ संकेतः कर्तुं न युज्यते। किंच यदि व्यतिरेक व्यभिचारः वारणीयः तर्हि किं न कल्प्यते कि यत् यावत्यः गोव्यक्तयः सन्ति तावतीषु सर्वासु गोशब्दस्य संकेतः ग्राहणीयः, तर्हि उच्यते एतत् कर्तुं न शक्यते। यतो हि संकेतग्रह काले यदा बालकः गोशब्दस्य पदार्थं प्रथमतया अवगच्छति तदानीं संसारे यावत्यः गोव्यक्तयः सन्ति ताः तत्र तस्य नेत्रयोः समक्षम् उपस्थिताः न भवन्ति। तो व्यक्तीनाम् आनन्त्यात् सर्वासु गोव्यक्तिषु गोशब्दस्य संकेतः कर्तुं न युज्यते। इदं न संभवति। अतः उक्तम् आनन्त्यात्। यदि यस्यां कस्याञ्चित् व्यक्तौ संकेतग्रहः स्वीक्रियते संकेतग्रहस्य या विषयः नास्ति तस्याः अपि व्यक्तेः अपि बोधः स्वीक्रियते तस्मात् शब्दात्, तदा तु शक्तिग्रहार्थक ज्ञानयोः स्वीकृतः यः कार्यकारण भावः तत्र व्यतिरेक व्यभिचारः आगच्छति, अर्थात कार्यकारण भावः एव विघटितः भवति। अतः पूर्वम् उक्तं यत् संकेत सहाय एव शब्दः अर्थ विशेषं प्रतिपादयति, अत्र एवकारः यः दत्तः तर्हि संकेतस्य अर्थोपस्थापने कारणत्वं सहाय शब्देन सूचितम् अस्ति।
अनुभव सिद्धम च एतद् वर्तते त एष कार्य कारण भावः विघटितः भवति और सर्वाः व्यक्तयः संकेत ग्रह काले उपस्थातुं न शक्यन्ते। यदि एवं उच्यते यत् एकः अलौकिकः सन्निकर्षः वर्तते सामान्य लक्षण नामा सन्निकर्षः संबंधः संकेतक ग्रह काले बालकः उपस्थितासु एव व्यक्तिषु गो व्यक्तिषु गोत्वं साक्षात्करोति तद्वित्राः एव व्यक्तयः तत्र तस्याक्षि गोचराः भवितुम् अर्हन्ति किन्तु तत्र गोत्व जातिः अपि अक्षि विषयः भवति। अतः ज्ञातं यत् वर्तते गोत्वम् अथवा गोत्व ज्ञान रूपम् गोत्व ज्ञान रूपः यः वर्तते सन्निकर्षः तेन अलौकिकेन सन्निकर्षेण बालकस्य बुद्धौ सकलाः गोव्यक्तयः उपस्थिताः भवन्ति। एवं गोत्वेन सन्निकर्षेण सर्वासु गोव्यक्तिषु उपस्थितासु तासु एव गोशब्दस्य संकेतः संभवति। अतः संकेतग्रह विषयता सर्वासां व्यक्तीनाम् अनेन प्रकारेण संकेतज्ञानं सर्वासु व्यक्तिषु जातम्। अतः व्यभिचार दोषः न भवति यतो हि संकेतग्रह विषयता सकलानां व्यक्तीनां वर्तते। अतः व्यभिचारः कथंचित् वारयितुं शक्यते। अतएव उक्तम् आनन्त्येऽपि हि भावानाम् एकं कृत्वोपलक्षणं शब्दः सुकर संबंधः न च व्यभिचरिष्यति इति। तर्हि व्यक्तौ एव संकेतः कथं न युज्यते? अस्य प्रश्नस्य समाधानं वर्तते यत् व्यक्तिषु यदि अनेन प्रकारेण संकेतग्रहः स्वीक्रियते तदा अनंत व्यक्ति प्रयुक्ताः अनंताः अभिधाः अत्र स्वीकरणीयाः। त अनंतानाम् अभिधानां स्वीकारे गौरवं भवति। अभिधायाः आनन्त्ये प्रयोजकं वर्तते व्यक्तीनाम् आनन्त्यम्। अतः गौरवं भवति। यदि जातौ स्वीक्रियते तर्हि जातिस्तु सकलासु व्यक्तिषु एका एव भवति। यतः एका एव अभिधा गोशब्दे स्वीकर्तुं शक्यते, गवादि शब्दे स्वीकर्तुं शक्यते। अतएव टीकाकारेषु अपि एतत् प्रसिद्धं पंडितराजेनापि उक्तम् अस्ति यत् एवं प्रकारेण व्यभिचार दोषस्य वारणे ही आनन्त्य दोषः अभिधानन्त्य दोषः निवारयितुं न शक्यते। अतः तथापि आनन्त्यात् व्यभिचाराच्च तत्र व्यक्तिषु संकेतः कर्तुं न शक्यते इति तदुपादौ एव संकेतः।